रक्षासूत्र बांधण्याचा मंत्र. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः तेन त्वाम बंधयामि रक्षेमाचलमाचल. येन बद्धो बली राजा दानवेंद्रो महाबलः
तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा
दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल।
येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल। येन बद्धो बलिराजा दानवेन्द्रो महाबलः तेन त्वां बन्धयामि रक्षेमाचलमाचल।